शांति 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 अथ श्रीनृसिंहस्तुतिः। उदयरविसहस्रद्योतितं रूक्षवीक्षं प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रं सुरपतिरिपुवक्षश्छेदरक्तोक्षिताङ्गं प्रणतभयहरं तं नारसिंहं नमामि। प्रलयरविकरालाकाररुक्चक्रवालम् विरलयदुरुरोचिरोचिता शान्तराल प्रतिभयतमकोपात्युत्कटोच्चाट्टहासिन् दह दह नरसिंहासह्यवीर्याहितं मे। सरसरभसपादापातभाराभिराव प्रचकितचलसप्तद्वन्द्वलोकस्तुतस्त्वं रिपुरुधिरनिषेकेणेव शोणाङ्घ्रिशालिन् दह दह नरसिंहासह्यवीर्याहितं मे। तव घन घन घोषो घोरमाघ्राय जङ्घा परिघमलघुमुरुव्याजते जोगिरिञ्च घनविघटितमागाद्दैत्यजङ्घालसङ्घो दह दह नरसिंहासह्यवीर्याहितं मे। कटकि कटकराजद्धाटकाग्र्यस्थल दुरादर्श्यां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणम् अहं प्रपद्ये अलक्ष्मीर्नेनस्य तात्वानां मुने। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोदबिल्वः कस्य फलानि तपसा नुदन्तु मायान्तराश्चापाह्या लक्ष्मीः। बंधना मृत्यु मुक्षेमामृतात् में आ जाना घंटा घंटा घंटे घंटे अघोरेभ्यः घोरेभ्यो भरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तुभ्यः आनन्दकर्पूरनीराजनं दर्शयामि। ॐ भगवते धनुः सुवासरव्याया कवयानो रुद्धं प्रया याति
रुद्रस्य वातनुर्घोरापापकाशने तया नस्तनुभासन्तमया त्रिदन्ताभिचाकसी श्रीपुरुषं जगतो रामसी यथानः सर्वमिथ्यदयक्ष्मकं सुमनासतो अध्यभूतविवक्ता प्रमोदयभ्यो वृषतो अहिमुञ्च सर्वान् जम्भयं सर्वान्यः असौ विरस्ताम्लो अरुणवसवक्रतुमङ्गलः ये क्षेमामुद्राव्यो दक्षिता सहस्रशोभै ीमहे असभ्यो वसत्पतिनीलद्वीपो विरोहितः उतैनं गोपा वृजन्नदहार्यः उतैनं विश्वाभूतानसुष्टोमुडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मनुषे अधो हि अस्य धर्मानो देव्यो नमः प्रमुश्च धन्मनस्तमुभयोरातियोज्यां यास्तते हस्तैषवत्पराता भगवो वपः अवतर्तनस्वरं सहस्राक्षदेशदे विशीर्यसिंहानां काशिपूर्णस्मुना भव नित्युन्दन कपट्टिनो विशल्योर्माणवागुता अनेसन्निषेषव आहुरस्य निषङ्गदिः याति हेत्यम्यूढुष्टमहस्ते प्रभुवदेदनुः तयास्मान् विश्वतस्मक्ष्मया परिभुजा नमस्ते अत्वायुधायाना तथाय विष्णवे मुखाभ्यामते नमो बहुभ्यां तव धन्मने हरिते हेतुर्विदुषेतुर्रश्मान् वनक्तु भवतः अधोये विष्णवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्भकाय त्रिप्रान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओंकाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तुभ्यः संवर्धाग्नितटी प्रदीप्ति कनकस्तत्वर्ति तेजोमयं गम्भीरध्वनि सामवेदजनकं ताम्राधरं सुन्दरं सुन्दरोलपिङ्गलजटाभार प्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वमुखं सूरिनः ॐ नमो भगवते रुद्राय ॐ मम अघोरेभ्यः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः बुद्धिकरणं इति पूजा महावाजातवेदुलक्ष्मी मनपदामिनी यस्यां हिरण्यं विद्येयं रामस्वं पुरुषानहम् अश्वपूर्वां मध्यां हस्तिनाथप्रबोधिनी श्रियं देवीमुपह्वये श्रीष्मां देवीजुष्टां कां स्मोषितां हिरण्यप्राकारमार्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थिता पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां ज्वलन्तीं श्रियं लोके देवदृष्टां धारां तां पद्मिनीं शरणं प्रपद्ये तस्मीर्नेन शतात्वानां गुणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तौ चोरभिर्वः तस्य फलानि तपसा रुदन्तु मायान्तरास्य बाह्या लक्ष्मीः उपैतुमां देवस्य किञ्चिन्मणिनाशः प्रादुर्भूतो अस्मिन् राष्ट्रेऽस्मिन् प्रीतिमुक्ति ददातु मे श्रुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् आर्तिकर्पूरम् ॐ कर्पूरहारति ॐ गन्धद्वारां दर्शयामि तुष्टां दर्शिनीं ईश्वरे सर्वभूतानां तां गोपवेशनीयम् ॐ అది ఆర్తించుకుంటారు ఇప్పుడు ఎవరు ఓం గంధాహారయామి గంధస్వరం విగ్రహం ఓం జలో ఓం గంధాహారయామి గంధస్వరం అక్షరాన్ కరిసి गन्धस्वरागणां समर्पयामि ॐ शिवाय नमः ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ अंटे उन्नंడి मंत्र ॐ शिवाय महेश्वराय शम्भवे नमः पिनाकिने नमः शेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः ॐ कपट्रिये नमः ॐ वीरभूताय नमः ॐ शंकराय नमः ॐ शूलपाणये नमः ॐ खट्वांगिने नमः ॐ विष्णुवल्लभाय नमः ॐ श्रीकृष्णाय नमः ॐ अंबिकानाथाय नमः ॐ श्रीकंठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रीकंठाय नमः ॐ सूर्याय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामाय नमः
सूदनाय नमः ओम गंगाधराय नमः ओम ललाटाक्षाय नमः कालकालाय नमः ओम प्रभृते नमः ओम भीमाय नमः ओम वरदहस्ताय नमः ओम मृगबाणय नमः जटाधराय नमः कैलासवासिने कवचने नमः कठोराय नमः ओम त्रिपुरांतकाय नमः ओम शांकाय नमः वृषभरूढाय नमः भस्मधृतिग्रहाय सामप्रियाय नमः सर्वमयाय त्रयीमूर्तिगणेश्वराय सर्वज्ञानाय पापविमोचनमूढाय पशुपते नमः देवाय महादेवाय नाभ्येन हरये नमः ओषधं विग्रह सहस्राक्ष